श्रीलक्ष्मीस्तोत्रं लोपामुद्राकृतं कृतं मातर्नमामि कमले पद्मायतसुलोचने श्रीविष्णुहृत्कमलस्ते विश्वमातर्नमोस्तु ते क्षीरसागरसत्पुत्री पद्मगर्भाफसुन्दरी लक्ष्मीप्रसीदसततं विश्वमातर्नमोस्तु ते महेन्द्रसदत्वं श्रीरुक्मिणी कृष्णभामिनी चन्द्रे प्रभा सूर्ये विश्वमातर्नमोस्तु ते स्मिताननि जगद्धात्रिशरण्ये सुखवर्तिनि जातवेदसिदहने विश्वमातर्नमोऽस्तु ते ब्रह्माणि त्वं सर्जनासि विष्णौ त्वं पोषिका सदा शिवे संहारिका शक्तिर्विश्वमातर्नमोऽस्तु ते त्वया सूरो गुणीविघ्नो धन्यो मान्यः कुलीनकः कलाशीलकलापाढ्यो विश्वमातर्नमोऽस्तु ते त्वया गजस्तुरङ्गश्शास्त्रै नृणं सरःसदः देवो गृहं श्रेष्ठा विश्वमातर्नमोऽस्तु ते त्वया पक्षी पशुः रत्नं पृथ्वी नरोवधुः श्रेष्ठा शुद्धा महालक्ष्मी विश्वमातर्नमोऽस्तु ते लक्ष्मी कमले पद्मे रमे पद्मोद्भवे जे विष्णु विष्णुपत्नीत्वं प्रसीद सततं प्रिये इति स्री लक्ष्मी, स्री लक्ष्मी स्तोत्रं सम्पूर्णम्